सान्द्रानन्दतनो हरेननुपुरा दैवासुरे सङ्गरे त्वत्कृतापि कर्मशेषवशतो ये तेन याथा गतिं तेषां भूतलजन्मनां दितिभुवां भारेण दूरादिता भूमि प्रापविरिञ्चमाश्रितपथं देवैः पुरै भागदैः हा हा दुर्जनभूरिभारमधितां पाथो निधौ पातकां एतां पालयहं तमेव विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुरप्रलाभविवशाम् आलोक्य धातामयीं देवानां वदनानि वीक्ष्य परितो दद्यौ भवन्तं हरे ऊषे चाम्बुजभूरमूनयिसुराः सत्यं दरिद्र्यावचः नन्वस्या भवतां च रक्षणविदो दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरःसरा वयमितो गत्वा पयोवारिधिं नत्वा तं स्तुमहे च वादिति ययुः साकं तवाकेतनम् ते मुक्तानिलशालिदुग्धजलधेः तीरं गता शङ्कताः यावत्पदचिन्तनैकमनसः तावत् सपादो जभोः त्वद्वासं हृदये निशम्य सकलान् आनन्दयन्नो शिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तथा कन्यताम् जाने दीनदशामहं दिविशतां भूमेश भीमै नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृक्ष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवातमिति त्वदीयवचनं पादौ च पूरुषिवान् श्रुत्वा कन्नरसायनं तव वचः सर्वेषु निर्वापिता स्वान्तेष्वीशघतेषु ताव कृपापीयूष तृप्तात्मसु विख्याते मधुरापुरे किल भवत्सान्नित्यपुण्योत्तरे धन्यां देवगणं धनमुतवहन् राजा ससूरात्मजः उद्वाहावसितो तदीयसहजः कंसोदसम्मानयन् नेतौ सोऽथतया गतपतिरते व्योमोत्थया त्वद्गिरा अस्याध्वामधिदुश्चमश्चमसुतो हन्तेति हन्तेरितः संत्रासा सतु हन्तुमन्तिकगतां तन्वीं कृपाणीमदात् गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतो तयातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत् त्वन्मनसैव नारदमुनिः प्रोचेश भोजेश्वरं यूयं नन्वसुरासुराश्च यधवो जानासि किं न प्रभो
मायावी सहरिद्भवत्पदकृते भावी सुरप्रार्थनात् इत्याकन्ययधूनधूतु न दसौ सौरेशशूनूनहन् प्राप्ते सप्तमगर्भधामहिपथो त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सज्जित्सुखैकात्मकः देवज्ञा जठरं विवेशितविभो संस्तूयमानः सुरैः सत्वं कृष्णविधूय रोगपटले भक्तिं परां देहि मे।